मध्ये तयोर्मणि मया पल्लवशाखा प्रसूनपक्ष्मळितां कल्पानोकहवाटीं कलये मकरन्दपङ्किलावालां तत्र मधुमाधवश्रीं तरुणीभ्यां तरलदृक्चकोराभ्याम् आलिङ्गितोऽवतान् माम् अनिशम्प्रथमर्तुरात्तपुष्पास्त्रः नमत तदुत्तरभागे नाकिपथोल्लङ्घिशृङ्गघातं सीसाकृतिं तुरीयं सितकिरणालोकनिर्मलं सी सालम् सालद्वयान्तराळे सरलालिकपोतचाटुसुभगायां सन्तानवाटिकायां सक्तं चेतोस्तु सततमस्माकं तत्र तपनातिरुक्षः शुक्रशुचिश्रीसहितो ग्रीष्मर्तुर्दिशतु कीर्तिमाकल्पम् उत्तरसीमनितस्य उन्नतशिखरोत्कम्पि हाटकपताकः हा, प्रकटयतु पञ्चमो नः प्राकारः कुशलमारकूटमयः प्राकारयोश्च मध्ये पल्लवितान्यभृतपञ्चमोन्मेषा हरिचन्दनद्रुवाटी हरतदा तत्र नभश्रीमुख्यैः तरुणीवर्गैः समन्वितः परितः वज्राट्टः समुखरो वाञ्छापूर्तिं तनोतु वर्षर्तुः मारुतयोजनदूरे महनीयस्तस्य चोत्तरे भागे भद्रं कृशीष्टषष्ठः प्राकारः पञ्चलोहधातुमयः अनयोर्मध्ये सन्ततम् अङ्कुरद्दिव्यकुसुमगन्धायां मन्दारवाटिकायां मानसमङ्गीकरोतु मे विहृतिम्